अस्य कुर्मो हरिवो मेदिनन्दवा देवीं वाचमजनगन्तदेवास्तां विश्वरूपाः पशवो वदन्ति स्थानामन्द्रे शमोर्जन्दुहाना धेनुर्वागस्मा तपधश्चुदयितो अलिं मुहूर्तस्य मुहूर्तोऽस्तु भगन्त्रीలు గట్టి మేళం కొట్టాలి గట్టి మేళం अयं मुहूर्तस्य मुहूर्तोऽस्तु मुहूर्तकाले सूर्यादीनान्त्यन्त आनुकूल्यता फलसिद्धिरस्तु अयं मुहूर्तस्य मुहूर्तोऽस्तु मुहूर्तकाले सूर्यादीनान्नवानां ग्रहाणामत्यन्त आनुकूल्यता फलसिद्धिरस्तु अयं मुहूर्तः शुभमुहूर्तोऽस्तु मुहूर्तकाले सूर्यादीनान्नवानां ग्रहाणामत्यन्त మళ్ళీ వేయాలి తాగాలి 3 సార్లు కేశవాది స్వాహ 3 సార్లు తాగాలి మగవాళ్ళు 3 సార్లు విడివిడిగా తాగాలి నారాయణాది స్వాహ మాధవాది స్వాహ 4వసారి చేయి కడుక్కోవాలి గోవిందాయ నమః అట్లాగే మగవాళ్ళు ఆడవాళ్ళకి వేయాలి చేతిలో చేయి కడుక్కోవాలి మళ్ళీ 3 సార్లు తాగాలి కేశవాయ నమః नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः परिकल्पयामि यशवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयो संस्मरणात् पुंसान्तर्पदो जयमङ्गलं शुक्लां वरधरं विष्णुं प्रतिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नौ सिदं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपदे तेङ्घ्रीगुं स्मरामि यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीवदयो भोजन्द्रवाणी धर्मकर्ममा स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजन्नित्यं प्रजामहिरणं हरिं सर्वरासर्वकार्येषु नास्तेषां मङ्गलं येषां मृतिस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषां जिगस्तेषां गुणस्तेषां पराभवः येषां देवर्ष्यामो हृदयस्थो जनार्दनः आपदामहर्तारं दातारं सर्वसम्पदां भगवान् ओम भूः ओम भवः ओम सुवः ओम महः ओम जनः ओम तपः ओम सत्यं ओम दत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मा बोध्योति प्रसोमृतं ब्रह्मभूर्भुवः श्री परमेश्वर प्रीत्यर्थौ शुभे शोभने मुहूर्ते श्री महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे कृष्णागोदावर्योर्मध्यदेशे कल्याणमण्डपे समस्तदेवतां ब्राह्मणे हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमानं व्यावहारिकचान्द्रमानेन क्रोधिनाम संवत्सरे उत्तरायणे वसन्त Please subscribe Pragna Media. Please like, share, subscribe to Pragna Media. Pragna Media, please do like, share and subscribe. Please subscribe to Pragna Media. Please like, share and comment if you like the video. Pragna Media.